हंसवासमायुक्ता विद्यादानकरी मम प्रथमं भारती नाम द्वितीयं च सरस्वती तृतीयं शारदा देवी चतुर्थं हंसवाहना पंचमं जगति ख्यातं षष्ठमं भागीरथी कदा कौमारी सप्तमं प्रोक्ता अष्टमं ब्रह्मचारिणी नवमं बुद्धिदात्री च दशमं प्रवरदायिनी एकादशं रुद्रघण्टा द्वादशं भुवनेश्वरी ब्राह्मी द्वादश नामानि त्रिसंज्ञय पटेलः सर्वसिद्धिकरी तस्या प्रसन्ना परमेश्वरी सा मे वसतु जिह्वाग्रे ब्रह्मरूपा सरस्वती। लक्ष्मी अष्टकम्। ओम देव्युवाच देवदेव महादेव त्रिकालज्ञ महेश्वर करुणाकर देवेश भक्तानुग्रहकारक अष्टोत्तर शतं लक्ष्म्या स्तोतुमिच्छामि तत्पतः। ईश्वर उवाच देवी साधु महाभागे महाभाग्यप्रदायकम् सर्वैश्वर्यकरं पुण्यं सर्वपापप्रणाशनं सर्वदारिद्र्यश्रवणं श्रवणाद्भुक्तिमुक्तिदं राजवर्षकरं दिव्यं गुह्यादुर्यतरं परं दुर्लभं सर्वदेवानां चतुष्षष्टिकलास्पदं पद्मादीनां वरान्तानां निधीनां नित्यदायकं समस्तदेव संसेव्यम् अनिमादश्च सिद्धिदं किमर्थपहुनोतेन देवी प्रत्यक्षदायकं तव प्रीत्या च वक्ष्यामि समाहितमाशृणु। अष्टोत्तरशतस्रस्या महालक्ष्मीस्तु देवता क्लीं बीजपदविक्षिप्तं शक्तिस्तु भुवनेश्वरी अङ्गन्यासकरन्यास सहित्यादिप्रकीर्तितः ध्यानं वन्दे पद्मकरां प्रसन्नवदनां सौभाग्यदां भाग्यदाम् हस्ताभ्यामभयप्रदां मणिगणे नानाविधैर्भूषितां भक्ताभीष्टफलप्रदां हरिहर ब्रह्मादिभिः सेवितां पार्श्वे पङ्कजशङ्खपद्मनिधिभिर्युक्तां सदा शक्तिभिः सरसिजनयने सरोजहस्ते धवलतरां सुगन्धमाल्यशोभे भगवति हरिवल्लभे मनोज्ञे त्रिभुवनभूतिकरि प्रसीद मह्यं प्रकृतिं विकृतिं विद्यां सर्वभूतहितप्रदां श्रद्धां विभूतिं सुरभिं नमामि परमात्मिकां वाचां पद्मालयां पद्मां सचिस्वाहां सदां सुधां धन्यां हिरण्मयीं लक्ष्मीं नित्यपुष्टां विभावरीं अदितिं च नितिं दीप्तां वसुधां वसुधारिणीं नमामि कमलां कान्तां क्षमां क्षीरोदसम्भवाम् अनुग्रहपरां बुद्धिं मनकां हरिवल्लभाम् अशोकामृतां दीप्तां लोकशोकविनाशिनीं नमामि धर्मनिलयां करुणां लोकमातरं पद्मप्रियां पद्महस्तां पद्माक्षीं पद्मसुन्दरीं पद्मोद्भवां पद्ममुखीं पद्मनाभप्रियां रमां पद्ममालाधरां देवीं पद्मिनीं पद्मगन्धिनीं पुण्यगन्धां सुप्रसन्नां प्रसादाभिमुखीं प्रभां नमामि चन्द्रवदनां चन्द्रां चन्द्रसहोदरीं चतुर्भुजां चन्द्ररूपां इन्दिरां इन्दुशीतलाम् आह्लादजननीं पुष्टिं शिवां शिवकरीं सतीं विमलां विश्वजननीं पुष्टिं दारिद्र्यनाशिनीं प्रीतिपुष्करिणीं शान्तां शुक्लमाल्याम्बरां श्रियं भास्करीं बिल्वनिलयां वरारोहां यशस्विनीं वसुन्धराम् उदाराङ्गां हरिणीं हेममालिनीं धनधान्यकरीं सिद्धिं श्रेयसौख्यशुभप्रदां रूपवेश्वगतानन्दां वरलक्ष्मीं वसुप्रदां शुभां हिरण्यप्राकारां समुद्रतनयां जयां नमामि मङ्गलां देवीं विष्णुवक्षस्थलस्थितां विष्णुपत्नीं प्रसन्नाक्षीं नारायणसमाश्रितां दारिद्र्यध्वंसिनीं देवीं सर्वोपद्रववारिणीं नवदुर्गां महाकालीं ब्रह्मविष्णुशिवात्मिकां त्रिकालज्ञानसम्पन्नां नमामि भुवनेश्वरीं लक्ष्मीं क्षीरसमुद्रराजतनयां श्रीरङ्गधामेश्वरीं दासीभूतसमस्तदेववनितां लोकैकदीपाङ्कुरां श्रीमन्मन्दकटाक्षलब्धविभवब्रह्मेन्द्रगङ्गाधरां त्वां त्रैलोक्यकुटुम्बिनीं सरसिजां वन्दे मुकुन्दप्रियां मातर्नमामि कमले कमलायताक्षी श्रीविष्णुहृत्कमलवासिनि विश्वमातः क्षीरोदजे कमलकोमलगर्भगौरी लक्ष्मी प्रसीद सततं समतां शरण्ये
त्रिकालं यो जपेद्विद्वान् षण्मासं विदितेन्द्रियः दारिद्र्यध्वंसिनी कृत्वा सर्वमाप्नोति यत्ततः पठे नित्यं सर्वदुःखोपशान्तये पठवस्तु चिन्तयेन् देवीं सर्वाभरणभूषि